श्रीकुमारकवचम्। ॐ नमो भगवते भवबन्धहरणाय सद्भक्तशरणाय शरवणभवाय शाम्भव विभवाय योगनायकाय भोगदायकाय महादेव सेनावृताय महामणिगणालङ्कृताय दुष्टदैत्यसंहरकारणाय दुष्ध्वंसविदारणाय शक्तिशूलगदा खड्गकेटकपाशाङ्कुशमुसलप्रासतोमरवरदाभयकरालङ्कृताय शरणागतरक्षणदीक्षाधुरन्धरचरणारविन्दाय सर्वलोकैकहर्त्रे सर्वनिगमगुह्याय कुक्कुटध्वजाय कुक्षिस्थाखिल ब्रह्माण्डमण्डलाय आखण्डलवन्दिताय हृदेन्द्र अन्तरङ्गाब्धिसोमाय सम्पूर्णकामाय निष्कामाय निरुपमाय निर्द्वन्द्वाय नित्याय सत्याय शुद्धाय बुद्धाय मुक्ताय अव्यक्ताय अबाध्याय अभेद्याय असाध्याय अविच्छेद्याय आद्यन्तशून्याय अजाय अप्रमेयाय अवट्मानसगोचराय परमशान्ताय परिपूर्णाय परात्पराय प्रणवस्वरूपाय प्रणतार्तिभञ्जनाय स्वाश्रितजनरञ्जनाय जय जय रुद्रकुमार महाबल पराक्रम त्रयस्त्रिंशत् कोटि देवतानन्द कन्द स्कन्द निरुपमानन्द मम ऋणरोग शत्रु पीडा परिहारं कुरु कुरु दुःखातुरुं ममानन्दय आनन्दय नरक भयान्माम्। मुद्धर उद्धर संसृतिक्लेशसिहितं मां सञ्जीवय सञ्जीवय वरदोऽसि त्वं सदयोऽसि त्वं शक्तोऽसि त्वं महाभुक्तिं मुक्तिं दत्त्वा मे शरणागतं मां शतायुषमवभो दीनबन्धो। दयसिन्धो कार्तिकेय प्रभो प्रसीद प्रसीद सुप्रसन्नो भव वरदो भव सुब्रह्मण्य स्वामी। ॐ नमस्ते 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 नमः। इति कुमारकवचम्। ॐ नमो भगवते भवबन्धहरणाय।